ओम श्री गणेशाय नमः। शनिदेव स्तोत्र विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषिः त्रिष्टुप्-छन्दः शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमतो बभ्रुः कृष्णः शनिपिङ्गलमन्दशौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराकिपुरुषैर्गेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभुजङ्गा पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यैर्मासगुणान्दलनारलोहेन नीलाम्बरदातनो वा प्रीणान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनैतटे च सरस्वती पुण्यजले गुह्याम् यो योगिना ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् सत्त्वग्रहवसिष्ठस्तदीयवारे च नरः सुखी स्यात् ग्रहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरिते पिनाकी एकस्त्रिधारिगयजुर्साममूर्ति तस्मै नमः श्रीरविनन्दनाय। संन्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्रैर्पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगभुक्तः
प्राप्नोति निर्वाणपदत्तदेन्ते कोणस्तपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः सैरे शनिश्चरो मन्दपिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय पठेत शनैश्चर कृतपीडा न कदाचित् भविष्यति। ओम श्री गणेशाय नमः। शनिदेव स्तोत्र विनियोगः। ओम अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषिः त्रिष्टुप्छन्दः शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमतो बभ्रुः कृष्णः शनिपिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराकिपुरुषैर्गेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभुजङ्गा पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्येवीर्मासगुणान्दलनारलोहेन नीलाम्बरदातनो वा प्रीणान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनैतटे च सरस्वती पुण्यजले गुह्याम् यो योगिना ध्यानगतोऽपि सूक्ष्मा तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् सत्त्वग्रहवसिष्ठास्तदीयवारे च नरः सुखी स्यात् ग्रहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य
त्राता हरिसो हरिते पिनाकी एकस्त्रिधारिगयजुर्साममूर्ति तस्मै नमः श्रीरविनन्दनाय संन्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्रैर्पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगभुक्तः प्राप्नोति निर्वाणपदत्तदेन्ते कोणस्तपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः शैरे शनिश्चरो मन्दपिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय पठेत शनैश्चरकृतपीडा न कदाचित् भविष्यति। ॐ श्री गणेशाय नमः। शनिदेव स्तोत्र विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषिः त्रिष्टुप्छन्दः शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमतो बभ्रुः कृष्णः शनिपिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराकिपुरुषैर्गेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभुजङ्गा पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्येवीर्मासगुणान्दलनारलोहेन नीलाम्बरदातनो वा प्रीणान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनै तटे च सरस्वती पुण्यजले गुह्याम् यो योगिना ध्यानगतोऽपि सूक्ष्म
तस्मै नमः श्री रविनन्दनाय। अन्यप्रदेशात् सत्त्वग्रहवसिष्ठस्तदीयवारे च नरः सुखी स्यात्। ग्रहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरिते पिनाकी। एकस्त्रिधारिगयजुर्साममूर्ति तस्मै नमः श्री रविनन्दनाय। संन्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्रैर्पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगभुक्तः प्राप्नोति निर्वाणपदत्तदेन्ते। कोणस्तपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः शैरे शनिश्चरो मन्दपिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय पठेत शनैश्चरकृतपीडा न कदाचित् भविष्यति। ॐ श्री गणेशाय नमः। शनिदेव स्तोत्र विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषिः त्रिष्टुप्छन्दः। शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमतो बभ्रुः कृष्णः शनिपिङ्गलमन्दशौरी। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराकिपुरुषैर्गेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभुजङ्गा पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। तिलैर्येवीर्मासगुणान्दलनारलोहेन नीलाम्बरदातनो वा
शान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय प्रयागकूले यमुनै तटे च सरस्वती पुण्यजले गुह्याम् यो योगिना ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्री रविनन्दनाय अन्यप्रदेशात् सत्त्वग्रहवसिष्ठस्तदीयवारे च नरः सुखी स्यात् ग्रहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरिते पिनाकी एकस्त्रिधारिगयजुर्साममूर्ति तस्मै नमः श्री रविनन्दनाय संन्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्रैर्पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगभुक्तः प्राप्नोति निर्वाणपदत्तदेन्ते कोणस्तपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः शैरे शनिश्चरो मन्दपिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय पठेत शनैश्चरकृतपीडा न कदाचित् भविष्यति। ॐ श्री गणेशाय नमः। शनिदेव स्तोत्र विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषिः त्रिष्टुप्छन्दः शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमतो बभ्रुः कृष्णः शनिपिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराकिपुरुषैर्गेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभुजङ्गा पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र
सेनानिवेशाः पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्येवीर्मासगुणान्दलनारलोहेन नीलाम्बरदातनो वा प्रीणान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुने तटे च सरस्वती पुण्यजले गुह्याम् यो योगिना ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् सत्त्वग्रहवसिष्ठस्तदीयवारे च नरः सुखी स्यात् ग्रहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरिते पिनाकी एकस्त्रिधारिगयजुर्साममूर्ति तस्मै नमः श्रीरविनन्दनाय संन्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्रैर्पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगभुक्तः प्राप्नोति निर्वाणपदत्तदेन्ते कोणस्तपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः शैरे शनिश्चरो मन्दपिप्पलादेन संस्तुतः एतानि 10 नामानि प्रातरुत्थाय पठेत शनैश्चरकृतपीडा न कदाचित् भविष्यति। ॐ श्री गणेशाय नमः। शनिदेव स्तोत्र विनियोगः। ॐ अस्य श्री शनैश्चर स्तोत्र मंत्रस्य दशरथ ऋषिः त्रिष्टुप्छन्दः शनैश्चरो देवता श्री शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमतो बभ्रुः कृष्णः शनिपिङ्गलमन्दसौरी नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराकिपुरुषैर्गेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीडयन्ति सर्वे विषमस्थितेन
तस्मै नमः श्री रविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभुजङ्गा पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीडयन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। तिलैर्येवीर्मासगुणान्दलनारलोहेन नीलाम्बरदातनो वा प्रीणान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय। प्रयागकूले यमुनै तटे च सरस्वती पुण्यजले गुह्याम् यो योगिना ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्री रविनन्दनाय। अन्यप्रदेशात् सत्त्वग्रहवसिष्ठस्तदीयवारे च नरः सुखी स्यात् ग्रहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरिते पिनाकी एकस्त्रिधारिगयजुर्साममूर्ति तस्मै नमः श्री रविनन्दनाय। संन्यष्टकं यः प्रयतः प्रभाते नित्यं सपुत्रैर्पशुबान्धवैश्च पठेच्च सौख्यं भुवि भोगभुक्तः प्राप्नोति निर्वाणपदत्तदेन्ते। कोणस्तपिङ्गलो बभ्रुकृष्णो रौद्रान्तको यमः शैरे शनिश्चरो मन्दपिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय पठेत शनैश्चरकृतपीडा न कदाचित् भविष्यति।